वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी। पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। महालक्ष्म्यै नमो नमः। सहस्रदलपद्मस्थे कोटिचन्द्रनिभानने पद्मपत्रविशालाक्षि పద్మావతి నమోస్తుతే. అఖిలాండకోటి బ్రహ్మాండ నాయకుడు, సంకటహరణుడు, అడుగడుగు దండాలవాడు, ఆనంద నిలయంలో వేంచేసి ఉన్నటువంటి శ్రీ శ్రీనివాసుని యొక్క పట్టపురాణి అలువేలు మంగమ్మ పద్మావతి తాయార్లుగా తిరుశకనూరు అయినటువంటి క్షేత్రంలో విలసిల్లి భక్తులందరికీ కూడా అనుగ్రహిస్తూ ఉన్నది. ప్రతినిత్యం కూడా మహాలక్ష్మి అయినటువంటి పద్మావతి అమ్మవార్లకు కళ్యాణ మహోత్సవం తిరుచానూరు దివ్యక్షేత్రంలో అత్యంత వైభవోపేతంగా పాంచరాత్ర ఆగమోక్తముగా నిర్వహింపబడుతుంది. కళ్యాణోత్సవంలో భాగంగా మొట్టమొదటగా విశ్వక్సేనారాధన, కలశారాధన, పుణ్యాహవచన కార్యక్రమాన్ని అర్చక స్వాముల వారు నిర్వర్తించబోతున్నారు. మహాలక్ష్మి అమ్మవారు స్వామివారి యొక్క పట్టపురాణి, పట్టమహిషి. ఆ మహాలక్ష్మి అమ్మవారు అందరినీ కూడా తన యొక్క దివ్యమైనటువంటి అనుగ్రహ దృష్టితో చూస్తూ చల్లని వరాలను కూడా ఇస్తూ ఉంటుంది. కళ్యాణ మహోత్సవాన్ని ప్రత్యక్షముగా పాలు పంచుకోవడం అనేటటువంటిది మన పూర్వజన్మ సుకృతం. అలా సాధ్యమవని వారి కోసం శ్రీ వెంకటేశ్వర భక్తి ఛానల్ వారు ప్రత్యక్ష ప్రసారాన్ని ఏర్పాటు చేసి మనకందరికీ కళ్యాణ మహోత్సవాన్ని చూసి తరించే సౌభాగ్యాన్ని మనకు కలుగజేశారు. ఇప్పుడు మనం చూస్తూ అమ్మవారి అనుగ్రహాన్ని పొందుదాం. ఈశానాం జగతోస్య వెంకటపతేర్విష్ణోః పరాం ప్రేయసీమని చక్కగా అమ్మవారిని స్తోత్రం చేస్తారు. ఆ తిరువేంకట ప్రభువులకు పట్టపుదేవేరి అయిన అలువేలు మంగమ్మ సాక్షాత్తు శ్రీ మహాలక్ష్మి స్వామివారికి అత్యంత ప్రియురాలు. ఆ తల్లి సమస్త లోకాలకు యజమానురాలు. ఆ అమ్మ ఎల్లప్పుడూ పద్మాసనంలో వేంచేసి సుకుమారమైన సుందరమైన చేతులలో पातः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी ज्ञेयमा पुणीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यंशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावानी स्वस्त्ययनीः सुदुघाहि घृतश्रुतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण। ఆత్మానం వనదే సదా. తేన సహస్రధారేణ పావమాన్యః పునంతు మా ప్రాజాపత్యం పవిత్రం శతోద్యామగం హిరణ్మయం తేన బ్రహ్మవిదో వయం పూతం బ్రహ్మ పునీమహే. ఇంద్రः సునీతి సహమా పునాతు సోమస్వస్త్యా వరుణः సమీచ్యా యమో రాజా ప్రమృణాభిः పునాతు మా జాతవేదామోర్జయంత్యా పునాతు భూర్భువः సువः తచ్చంయోరావృణీమహే. గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः. ఊర్ధ్వం జగాతు భేషజం. షణ్ణో అస్తు ద్విపదే షంచత్పదే. ఓం శాంతి శాంతి శాంతి. స్వాజుష్టం ప్రోక్షామి వేదేరసి బర్హిషే స్వాజుష్టాం ప్రోక్షామి బర్హిరసి శుభ్య స్వాజుష్టం ప్రోక్షామి పూర్ణం పదసంపామి శ్వాస దేవేభ్యः गोपादये स्वाहा भुवनपदये स्वाहा भूतानां पदाय स्वाहा गन्धर्वस्वा विश्वावसपरे दस्मादुविघ्नस्यारिष्ये यजमानस्य परिधिरस्यग्निर्लेलितः इन्द्रस्य बाहुरसि दक्षिणो विश्वस्यारिष्ये यजमानस्य परिधिरस्यग्निर्लेलितः मित्रावरुणात्तरतः परे धत्तां ध्रुवेण धर्माण विश्वस्यारिष्ये यजमानस्य परिधिरस्यग्निर्लेलितः एतिहोत्रन्वागवेद्युमन्तज्ञसमेधेमहे अग्ने बृहन्तमध्वरे समिदासि सूर्यस्त्वा पुरस्तात्पातु कस्यास्य दभिषस्ते सवितुर्बाहोस्थाः ऊर्णं मृदसं श्वासस्थं देवेभ्यः आत्वावसवो रुद्रा आदित्याः सदन्तो घृताच्चासि जोर्नामसेदं प्रियेण धाम्ना प्रिय सदासु सेद घृताच्चस्योपभृन्नामसेदं प्रियेण धाम्ना प्रिय सदासु सेद घृताच्चासि ध्रुवानामसेदं प्रियेण धाम्ना प्रिय सदासि सेद प्रियेण धाम्ना प्रिय सदासि सेद ध्रुवा आसदं कृतस्य यो नदा विष्णो पाहि पाहि यज्ञं पाहि यज्ञपादिं पाहि मां यद्यन्यम् अग्नेः वाजजित्वाजं त्वा सरिष्यन्तं वाजजितज्ञसम्मार्ज्मे नमो देवेभ्यः स्वधा पितृभ्यः सुयमे मे भूयास्तम् अस्कन्नमद्याज्यं देवेभ्यः सम्प्रेयासम् अग्रेण विष्णो मा त्वावक्रमिषम् वसोमते छायामुपस्थेषं विष्णोस्थानामसे यत इन्द्रो वीर्यमकर्णो दोर्ध्वर आस्थात् अग्नेर्होत्रं वेत्तोत्यम्। अवादां वा वा पृथिवे अवत्वं या वा पृथिवे स्वेष्टकृद्देवेभ्य इन्द्र आज्येन हविषा भूत् स्वाहा। संज्योतिषा ज्योतिः अत्र पितरो मादयध्वं यथा भागमावृषायध्वम् अमे मदन्त पितरो यथा भागमावृषायिषता। उपाहोता पृथिवे मातोपमां पृथिवे माता ह्वायताम् अग्निराग्नेऽग्रात् स्वाहा। उपाहोतोद्योष्पितोपमां द्योष्पिता ह्वायताम् अग्निराग्नेऽग्रात् स्वाहा। मयेदमिन्द्र इन्द्रियं ददात्वस्मान् रायो मघवानस्य जन्ताम्। अस्माकज्ञा सन्त्वाशिषः सत्यानः सन्त्वाशिषाः। अग्नेवाजयद्वाजं त्वा ससृवाग्सं वाजजितग्सं मार्ज्मे। देवासवितरतं त्वा वृणते बृहस्पतिं ब्रह्माणं। तदहं मनसा प्रब्रवीमि। मनो गायत्र्यै गायत्रे द्रष्टभे द्रष्टव्यगत्यै जगत्यनुष्टभे। अनुष्ट प्रजापातय प्रजापातर्विश्वेभ्यो देवेभ्यः। बृहस्पतिर्देवानां ब्रह्माहं मनुष्याणां। भूर्भुवः स्वर्निरस्तः पाप्मेदमहं बृहस्पते सदासि सेदामि। मित्रस्य त्वा चक्षुषा प्रदेक्षे देवस्य त्वा सवितः प्रसवेश्विना। बाहुभ्यां पूर्णाहस्ताभ्याम् प्रते गृह्णामि पृथिव्यास्त्वा नाभौ साधयाम्यदित्या उपस्थे। देवस्य त्वा सवितः प्रसवेश्विनोर्बाहुभ्यां वोष्णाहस्ताभ्याम् आददेग्नेष्वास्येन प्राश्नामि बृहस्पतिर्मुखेन। या अप्सन्दर्देवतास्था इदग्नशमयन्तो स्वाहा। कृतं जठरमिन्द्रस्य गच्छ घसिना मे मा सम्पृद्धा ऊर्ध्वं मे नाभेस्सेदा। इन्द्रस्य त्वा जठरे साधयामि। प्रजापातिर्भागोऽस्योर्जस्वान् पयस्वान्। प्राणापानो मे पाहि समानो व्यानो मे पाह्युदानो व्यानो मे पाहि। ऊर्जस्योर्जं मये धेह्यक्षेतिरसि मा मे क्षेष्ठा। अमुत्रामुष्मिन् लोकैः च एषा ते अग्ने समित्तया वर्धस्व चाचप्यायस्व। वर्धिषेमहे च वयमाचप्यासिषेमहे। एतत्ते देवसवितर्यज्ञं प्राहुर्बृहस्पतये ब्रह्मणे। तेन यज्ञमवतेन यज्ञपतिं तेन मामव। मनो ज्योतिर्जुषतामाज्यस्य बृहस्पतिर्यज्ञमिमन्तनोतु। अरिष्टं यज्ञज्ञसमिमं दधातु विश्वे देवास। इह मादयन्तामो प्रतिष्ठा अग्ने सोमयोरुज्येति मनोर्येषं वाजस्य मा प्रसवेन प्रोहामे अग्ने सोमौ तमपनुदतां योऽस्मान् वेष्टियं च वयं विष्णो वाजस्यैनं प्रसवेनापोहामे इन्द्राग्न्योरुज्येति मनोर्येषं वाजस्य मा प्रसवेन प्रोहामे इन्द्राग्ने तमपनुदतां योऽस्मान् वेष्टियं च वयं विष्णो वाजस्यैनं प्रसवेनापोहामे वसुभ्यस्त्वा रुद्रेभ्यस्त्वादित्येभ्यस्त्वा सञ्जानादान्या वा पृथिवे मित्रावरुणो त्वा वृष्ट्यावदाम् यन्तो वयोरिप्तोरिहानामरुतां वृषातें गच्छा वसा वृष्टिर्भूत्वा दिवं गच्छ ततो नो वृष्टिमावाह चक्षुष्पासि चक्षुर्मे पाहि यं पारिधिं पर्यधत्था अग्ने देव पणिभिर्गुह्यमानः तन्त एतमनुजोषं भराम्येषणे त्वदप चेतयाते अग्ने प्रियं पाथोपेतं सज्ञश्रवभागास्थेष बृहन्तः प्रस्तरेष्ठाः परिदयश्च देवाः इमां वाचमभिविश्वे गृणन्त आसद्यास्मिन् बर्हिषे मादयध्वग् स्वाहा घृता चेस्तोधुर्योपातज्ञ स्वम्नेस्थ स्वम्ने मा धत्तम् अग्नदब्दायोषेतमपाहिमादित्यो पाहि प्रसत्ये पाहि दुरेष्टे पाहि दोरत्मन्ये अविषण्णप्यतं कृणु सुषदायो नो स्वाहा वाट् अग्नये संभे सपातये स्वाहा सरस्वत्यै यशो भगिन्यै स्वाहा ओकाले मुशाले यच्च शोर्पासि श्लेष दिशति यत्कपाले उत्पृशो विपृशः सञ्जोमि सत्याः सन्त यजमानस्य कामा स्वाहा आप्यायतां ध्रुवा हविषा घृतेन यज्ञं यज्ञं प्रते देवयद्भ्यः सूर्याया ऊर्ध्वो आदित्या उपस्थ उर्धारा पृथिवी यज्ञ अस्मिन् देवा गातुविदो गातुमित्वा गातुमेताम् मनसस्पत इमं देव यज्ञज्ञ स्वाहा वाते धाः संबर्हिरं दाग्हविषा घृतेन समादित्यैर्वसोभिः सम्मरुद्भिः समिन्द्रो विश्वदेवेभिरङ्गां दिव्यन्नभो गच्छतु यत्स्वाहा कस्त्वा विमुञ्चति सत्त्वा विमुञ्चति कस्मै त्वा विमुञ्चति तस्मै त्वा विमुञ्चति पोषाय रक्षसां भागोऽसि देशोऽस्युपवेशोद्वेषतो ग्रीवा उपवेविद्धि वेषो अग्ने सुभगधारयेह वृद्धाः कार्पण्या अनापाहिनो यथासम्। जुहोमि त्वा सुभगसौभगाय पुरोत्तमं पुरोतस्रस्यन् संवत्स सा पयसा सन्तनोभिरगन्महि मनसा सद्गशिवेन त्वष्टा सुदत्रो विदधातुरायो नो मार्ष्टो तन्वो यद्विलिष्टम् यज्ञसञ्चातवाच शिवे मे सन्तिष्ठस्वारिष्टे मे सन्तिष्ठस्वस्विष्टे मे सन्तिष्ठस्व दिव्यक्रग्रस्तजागतेन छन्दसा ततो निर्मुक्तः योऽस्मान् वेष्टयं च वयं विष्मः अन्तरिक्षे विष्णुर्व्यक्रग्रस्तत्रेष्टोभेन छन्दसा ततो निर्भक्तः योऽस्मान् वेष्टयं च वयं विष्मः पृथिव्यां विष्णुर्व्यक्रग्रस्तगायत्रेण छन्दसा ततो निर्भक्तः योऽस्मान् वेष्टयं च वयं विष्मः अस्मादन्नादस्य प्रातिष्ठाया अगन्न स्वाहा संज्योतिषा भूमा स्वयं भोरासि श्रेष्ठो वर्चोद वच्चो मे देहि सूर्यस्यावृतमन्वावर्ते अग्नेः गृहपते सुगृहपतिरहं त्वया गृहपत्या भूयासम् सुगृहपतिस्त्वं मया गृहपत्या भूयाः अस्थोरिणो गार्हपत्यानि सन्तु शतज्ञहिमाः तिग्मेनस्तेजसा सज्ञसि साधे सूर्यस्य व्रतमन्वावर्ते उर्विष्णो विक्रमस्वरुक्षयायणस्कृधि घृतं हृदयोने पिबप्रप्रयज्ञपतिराम् ततो सन्तोरस्यमो मातनुहे अस्मिन् यज्ञस्याग्साधुकृत्यायामस्मिन् लोके इदं मे कर्मेदं वीर्यं पुत्रोऽनुसन्तानोत् अग्नेव्रतपदे व्रतमाचारिषं तदशकं तन्मे राधे इदमहं य एवास्मि स एवास्मि अग्नये गव्यवाहनाय स्वाहा सोमाय विद्महे स्वाहा अपाहता असुरा रक्षाग्शिवे दिशदाः ये रूपाणि प्रतिमुञ्चमाना असुराः सन्तः स्वधया चरन्ति परापुरो निपुरो भन्त्यग्निष्टां लोकात् प्रणोदात्यस्मात् अत्र पितरो मादयध्वं यथा भागमावृषायध्वम् अमे मदन्त पितरो यथा भागमावृषायिषतः नमो वः पितरः सुष्माय नमो वः पितरस्तपसे नमो वः पितरो यज्जीवन्तस्मै नमो वः पितरो रसाय नमो वः पितरो घोराय मन्यवे स्वधायै वः पितरो नमः एतद्वः पितरो वासो गृहान्नः पितरो दत्ता उदायुषास्त्वायुषोत्पर्जन्यस्य धामभिः उदस्थाममृता अणो। आधत्त पितरो गर्भं कुमारं पुष्करस्रजं यथेह पुरुषो सत् ऊर्जं वहं देरमृतं घृतं पयः केलालं परिसृतं स्वधास्था तर्पयत मे पितॄन्। होता अध्वर्युम् अभ्याह्वयत इत्यभि आह्वयते वज्रम् एनम् अभिप्रेति वर्तयति उक्थशा इत्युक्थशाः इति आह प्रातः सवनमिति प्रातः सवनम् प्रतिगीर्येति प्रतिगीर्य त्रीणि एतानि अक्षराणि त्रिपदेति त्रिपदाः गायत्री गायत्रं प्रातः सवनमिति प्रातः सवनं गायत्र्या एव प्रातः सवन इति प्रातः सवने वज्रम् अन्तः धत्ते उक्थं वाचि इति आह माध्यन्दिनं सवनं प्रतिगीर्येति प्रतिगीर्या चत्वारि एतानि अक्षराणि चतुष्पदेति चतुः पदाः त्रिष्टुप् माध्यन्दिनं सवनं त्रिष्टुभा एव माध्यन्दिने सवने वज्रम् अन्तः धत्ते उक्थं वाचि इन्द्राय इति आह तृतीयसवनमिति तृतीयसवनं प्रतिगीर्येति प्रतिगीर्या सप्त एतानि अक्षराणि सप्तपदेति सप्तपदा शाक्वरी शाक्वरा शाक्वरा वज्रः वज्रेण एव तृतीयसवन इति तृतीयसवने वज्रम् अन्तः धत्ते ब्रह्मवादिन इति ब्रह्मवादिनः परन्तु तु वै अध्वर्युः स्यात् यः यथा सवनमिति यथा सवनं प्रतिगर इति प्रतिकरे छन्दागंसि सम्पादयेदिति सम्पादयेत् तेजः प्रातः सवन इति प्रातः सवने आत्मन् दधीत इन्द्रियम् माध्यन्दिने सवने पशून् तृतीय सवन इति तृतीय सवने इति उक्थशा इत्युक्थशाः इति आह प्रातः सवनमिति प्रातः सवनं प्रतिगीर्येति प्रतिगीर्या त्रीणि एतानि अक्षराणि त्रिपदेति त्रिपदा गायत्री गायत्रं प्रातः सवनमिति प्रातः सवनं प्रातः सवन इति प्रातः सवने एव प्रतिगर इति प्रतिगरे छन्दागुंसि समिति पादयति अथो इति तेजः वै गायत्री तेजः प्रातः सवनमिति प्रातः सवनं तेजः एव प्रातः सवन इति प्रातः सवने आत्मन् धत्ते उक्थं वाचि इति आह माध्यन्दिनं सवनं प्रतिगीर्येति प्रतिगीर्या चत्वारि एतानि अक्षराणि चतुष्पदेति चतुः पदा त्रिष्टुप् त्रैष्टुभं माध्यन्दिनं सवनं माध्यन्दिने एव सवने प्रतिगर इति प्रतिगरे छन्दागुंसि समिति पादयति अथो इति इन्द्रियं वै त्रिष्टुक् इन्द्रियं माध्यन्दिनं सवनम् इन्द्रियम् एव माध्यन्दिने सवने आत्मन् धत्ते उक्थं वाचि इन्द्राय इति आह तृतीय सवनमिति तृतीय सवनं प्रतिगीर्येति प्रतिगीर्या सप्त एतानि अक्षराणि सप्तपदेति सप्तपदा शक्वरी शाक्वराः पशवः जागतम् तृतीय सवनमिति तृतीय सवनं तृतीय सवन इति तृतीय सवने एव प्रतिगर इति प्रतिगरे छन्दागंसि समिति पादयति अथो इति पशवः वै जगति पशवः तृतीय सवनमिति तृतीय सवनं पशून् एव तृतीय सवन इति तृतीय सवने आत्मन् धत्ते यत् वै होता अध्वर्युम् अभ्याह्वयत इत्यभि आह्वयते आव्यम् अस्मिन् दधाति तत् यत् न अपहनीतेत्यपहनीता पुरा अस्य संवत्सरादिति संवत्सरात् गृहे एति वेवीरन् शोगुंस आमोदः इव इति। प्रत्याह्वयत इति प्रति आह्वयते तेन एव तत् अपेति हते यथा वै आयतामित्या यतां प्रतीक्षत इति प्रतीक्षते एवम् अध्वर्युः प्रतिगरमिति प्रतिगरं प्रतीति ईक्षते यत् अभिप्रतिगृणीयादित्यभि प्रतिगृणीयात् यथा आयतयेत्या यतया समृच्छत इति समृच्छते तादृक् एव तत् यत् अर्धर्चादित्यर्धर्चात् लुप्येत यथा धावद्भ्य इति धावद्भ्यः हीयते तादृक् एव तत् प्रबाहुगिति प्राबाहुक् वै ऋत्विजाम् उद्गीथा इत्युत गीथाः उद्गीथ इत्युत गीथः एव उद्गातृणामित्युत गातृणाम् ऋचः प्रणव इति प्राणवः उक्थशगंसिनामित्युक्थ शगंसिनाम् प्रतिगर इति प्रतिगरः अध्वर्यूणां यः एवं विद्वान् प्रतिगृह्णातीति प्रतिगृह्णाति अन्नाद इत्यन्न अतः एव भवति एति अस्या प्रजायामिति प्रजायां वाजी जायते इयं वै होता असौ अध्वर्युः यत् आसीनः शगंसति अस्याः एव तत् होता न एति आस्ते इवाहि इयम् अथो इति इमाम् एव तेन यजमानः दुहे यत् तिष्ठन् प्रतिगृह्णातीति प्रतिगृह्णाति अमुष्याः एव तत् अध्वर्युः न एति तिष्ठति इव हि असौ अथो इति अमुम् एव तेन यजमानः दुहे यत् आसीनः शगंसति तस्मात् इतः प्रदानमितीतः प्रदानं देवाः उपेति जीवन्ति यत् तिष्ठन् प्रतिगृह्णातीति प्रतिगृह्णाति तस्मात् अमुतः प्रदानमित्यमुतः प्रदानं मनुष्याः उपेति जीवन्ति यत् प्राङ् आसीनः शगंसति प्रत्यङ् तिष्ठन् प्रतिगृह्णातीति प्रतिगृह्णाति तस्मात् प्राचीनं रेतः धीयते प्रतीचीः प्रजा इति प्रजाः जायन्ते यत् वै होता अध्वर्युम् अभ्याह्वयत इत्यभि आह्वयते वज्रम् एनम् अभिप्रेति वर्तयति पराङ् एति वर्तते वज्रम् एव तत् करोति। उपयाम गृहीत इत्युपयाम गृहीतः असि वाक्षसदिति वाक्षासत् असि वाक्पाभ्यामिति वाक्पाभ्यां त्वा क्रतुपाभ्यामिति क्रतुपाभ्याम् अस्य यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्याम् गृह्णामि उपयाम गृहीत इत्युपयाम गृहीतः असि ऋतसदित्यृतसत् असि चक्षुष्पाभ्यामिति चक्षुः पाभ्यां त्वा कर्तुपाभ्यामिति क्रतुपाभ्याम् अस्य यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्यां गृह्णामि उपयाम गृहीत इत्युपयाम गृहीतः असि श्रुतसदिति श्रुतसत् असि श्रोत्रपाभ्यामिति श्रोत्रपाभ्यां त्वा क्रतुपाभ्यामिति क्रतुपाभ्याम् अस्य यज्ञस्य ध्रुवस्य अध्यक्षाभ्यामित्यधि अक्षाभ्यां गृह्णामि देवेभ्यः त्वा विश्वदेवेभ्य इति विश्वदेवेभ्यः त्वा विश्वेभ्यः त्वा देवेभ्यः विष्णो उरुक्रमेत्युरुक्रम एषः ते योनिः तं रक्षत्वा तं रक्षस्व एषः ते सोमः तं रक्षस्व तं ते दुश्चक्षा इति दुःचक्षाः मा अवेतीख्यत् मयि वसुः पुरो वसुरिति पुरः वसुः वाक्पा इति वाक्पाः वाचं मे पाहि मयि वसुः विदद्वसुरिति विदत् वसुः चक्षुष्पा इति चक्षुः पाः चक्षुः मे पाहि मयि वसुः संयद्वसुरिति संयत् वसुः श्रोत्रपा इति श्रोत्रपाः श्रोत्रं मे पाहि भूः असि श्रेष्ठः रश्मीनां। प्राणपा इति प्राणापाः प्राणमिति प्राणं मे पाहि। धूः असि श्रेष्ठः रश्मीनाम् अपानपा इत्यपानपाः अपानमित्यपानं मे पाहि। यः नः इन्द्रवायु इति इन्द्रवायुः मित्रावरुणाविति मित्रावरुणौ अश्विनौ अभिदासतीत्यभिदासति भ्रातृव्यः उत्पिपीत इत्युत् पिपीते शुभः पति इति इदम् अहं तं धरं पादयामि। यथा इन्द्र अहम् उत्तम इत्युत्तमः चेतयानि। प्रेति सह अग्ने तव ऊतिभिरित्यूतिभिः सुवीराभिरिति सुवीराभिः तरति वाजकर्मभिरिति वाजकर्माभिः यस्य त्वं सख्यम् आविथ। प्रेति होत्रे पूर्व्यं वचः अग्नये भरत बृहत् पिपामिति विपां ज्योतिगंषि बिभ्रते न वेधसे अग्ने त्रीते वाजिना त्रिसधस्थेति सधस्था तिस्रः ते जिह्वाः ऋतजातेत्यृतजाता पूर्वीः तिस्रः ऊते तनुवः देववाता इति देववाताः ताभिः नः पाहि गिरः अप्रयुच्छन्नित्यप्रयुच्छन् समिति वां कर्मणा समिति ईशा। हिनोमि इन्द्र विष्णु इतीन्द्र विष्णु अपसः पारे अस्य जुषेथां यज्ञं द्रविणं च भक्तम् अरिष्टैः नः पथिभिरिति पथिभिः पारयन्ता उभा जिज्ञथुः न परेति जयेथे इति न परेति जिज्ञे एकतरः छना एनोः इन्द्रः च विष्णो इति यत् अपस्पृधेथां त्रेधा सहस्रं वीति तत् ऐरयेथां त्रीणि आयुगुंषि तव जातवेद इति जाता वेदः तिस्रः आजानीरित्या जानीः उषसः ते अग्ने एताभिः देवानाम् अवः यक्षि विद्वान् अथ भव यजमानाय शंयोः अग्निः त्रीणि त्रिधातूनि त्रिधातूनि एति क्षेति विदथा कविः सः त्रीन् एकादशान् इह यक्षत् च विप्रयत् च नः विप्रः एति क्षेति विदथा कविः सः त्रीन् एकादशान् इह यक्षत् च विप्रयत् च नः विप्रः दूतः परिष्कृतः नभन्ताम् अन्यके समे इन्द्र विष्णु इतीन्द्र विष्णु दृगंहिताः शम्बरस्य नवापुरः नवतिं च श्न्यथिष्टम् शतं वर्चिनः सहस्रं च साकं हथः अप्रति असुरस्य वीरा माता महिषम् अन्विति अवेनत् अमी इति त्वा आजहति पुत्र देवाः अथ अब्रवीत् वृत्रम् इन्द्रः हनिष्यन् सखे विष्णो इति वितरमिति वितरं वीति क्रमस्व। अग्ने तेजस्विन् तेजस्वी त्वं देवेषु भूयाः तेजस्वन्तं माम् आयुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु दीक्षायै च त्वा तपसः च तेजसे जुहोमि तेजो विदिति तेजः वित् असि तेजः मा आत्मा हासीत् मा अहं तेजः हासिषं मा मां तेजः हासीत् इन्द्र ओजस्विन् ओजस्वी त्वं देवेषु भूयाः ओजस्वन्तं माम् आयुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु। ब्रह्मणः च त्वा क्षत्रस्य च ओजसे जुहोमि ओजो विदित्योजः वित् असि ओजः मा आत्मा हासीत् मा अहम् ओजः हासिषं मा माम् ओजः हासीत् सूर्य भ्राजस्विन् भ्राजस्वी त्वं देवेषु भूयाः भ्राजस्वन्तं माम् आयुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु। वायोः च त्वा अपां च भ्राजसे जुहोमि सुवर्पिदिति सुवहावित् असि सुवः मा हासीत् मा अहं सुवः हासिषम् मा मां सुवः हासीत् मयि मेधां मयि प्रजामिति प्राजां मयि अग्निः तेजः दधातु मयि मेधां मयि प्रजामिति प्राजां मयि इन्द्रः इन्द्रियं दधातु मयि मेधां मयि प्रजामिति प्राजां मयि सूर्यः भ्राजः दधातु। वायुः हिङ्कर्तेति हिं कर्ता अग्निः प्रस्तोतेति प्रस्तोता प्रजापतिरिति प्रजापतिः साम बृहस्पतिः उद्गातेत्युत् गाता विश्वे देवाः उपगातार इत्युपगातारः मरुतः प्रतिहर्तार इति प्रतिहर्तारः इन्द्रः निधनमिति निधनं ते देवाः प्राणभृत इति प्राणभृतः प्राणमिति प्राणं मयि दधतु एतत् वै सर्वम् अध्वर्युः उपाकुर्वन्नित्युप आकुर्वन् उद्गातृभ्य इत्युद्गातृभ्यः उपाकरोतीत्युप आकरोति ते देवाः प्राणभृत इति प्राणभृतः प्राणमिति प्राणं मयि दधतु इति आह एतत् एव सर्वम् आत्मन् धत्ते इडा देवहूरिति देवहूः मनुः यज्ञनीरिति यज्ञानीः बृहस्पतिः उक्था मदानीत्युक्थ मदानी शगंसिषत् विश्वे देवाः सूक्तवाच इति सूक्तवाचः पृथिवी मातः मा आहिगंसीः मधु मनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीमिति मधुमतीं देवेभ्यः वाचम् उद्यासम् शुश्रूषेण्यां मनुष्येभ्यः तं मा देवाः अवन्तु शोभायै पितरः अन्विति मदन्तु वसवः त्वा प्रेति बृहन्तु गायत्रेण छन्दसा अग्नेः प्रियं पाथः उपेति इहि रुद्राः त्वा प्रेति बृहन्तु त्रैष्टुभेन छन्दसा इन्द्रस्य प्रियं पाथः उपेति इहि आदित्याः त्वा प्रेति बृहन्तु जागतेन छन्दसा विश्वेषां देवानां प्रियं पाथः उपेति इहि मान्दासूते शुक्र शुक्रम् एति धूनोमि बन्धनासु कोतनासु नूतनासु रेषीषु मेषीषु वाशीषु विश्वभृत्स्विति विश्वभृत्सु माध्वीषु ककुहासु शक्वरीषु शुक्रासु ते शुक्र शुक्रम् एति धूनोमि शुक्रं ते शुक्रेण गृह्णामि अह्नः रूपेण सूर्यस्य रश्मिभिरिति रश्मिभिः एति अस्मिन् उग्राः अचुच्यवुः दिवः धाराः असश्चत ककुहं रूपं वृषभस्य रोचते बृहत् सोमः सोमस्य पुरोगा इति पुरः गाः शुक्रः शुक्रस्य पुरोगा इति पुरः गाः यत् ते सोम अदाभ्यं नाम जागृवे तस्मै ते सोम सोमाय स्वाहा उशिक त्वं देवा सोम गायत्रेण छन्दसा अग्नेः प्रियं पाथः अपीति इहि वशी त्वं देव सोम त्रैष्टुभेन छन्दसा इन्द्रस्य प्रियं पाथः उपेति इहि अस्मत्सखेत्यस्मत् सखा त्वं देव सोम जागतेन छन्दसा विश्वेषां देवानां प्रियं पाथः अपीति इहि एति नः प्राण इति प्राणः एतु परावत इति परावतः एति अन्तरिक्षात् दिवः परि आयुः पृथिव्याः अधीति अमृतम् असि प्राणायेति प्राणाय त्वा इन्द्राग्नि इति इन्द्र अग्नि मे वर्चः कृणुतां वर्चः सोमः बृहस्पतिः वर्चः मे विश्वे देवाः वर्चः मे दत्तम् अश्विना दधन्वे वा यत् ईम् अन्विति वोचत्। ब्रह्माणि वेः उ तत् परीति विश्वानि काव्या नेमिः चक्रम् इव अभवत्। एतत् वै अपाम् नामधेयमिति नामधेयम् गुह्यम् यत् आधावा इत्या आधावाः मान्दासु ते ए शुक्र शुक्रम् एति धूनोमि इति आह अपाम् एव नामधेयेनेति नामधेयेन गुह्येन दिवः वृष्टिम् अवेति रुन्धे शुक्रम् ते ए शुक्रेण गृह्णामि इति आह। एतत् वै अह्नः रूपम् यत् रात्रिः सूर्यस्य रश्मयः वृष्ट्या आह ईशते अह्नः एव रूपेण सूर्यस्य रश्मिभिरिति रश्मिभिः दिवः वृष्टिं च्यावयति एति अस्मिन् उग्राः अचुच्यवुः इति आह। यथा यजुरिति यथा यजुः एव एतत् ककुहं रूपं वृषभस्य रोचते ए बृहत् इति आह। एतत् वै अस्य ककुहं रूपं यत् वृष्टिः रूपेण एव वृष्टिम् अवेति रुन्धे यत् ते सोम अदाभ्यं नाम जागृवि इति आह। एषः ह वै हविषा हविः यजति यः अदाभ्यं गृहीत्वा सोमाय जुहोति परेति वै एतस्य आयुः प्राण इति प्राणः एति। संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभात् सम्भान् ज्योतिष्कागिस्तेजस्वानातपद्युस्तपन्नभि तपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। అవధరించగదయ్య అన్ని రసములు నీవు తివురుచునవ్వెనిరే తేనె మోవి రసము. అవధరించగదయ్య అన్ని రసములు నీవు తివురుచునవ్వెనిరే తేనె మోవి రసము. చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము. చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీరరసము. కలయురతి కాంక్షలను కరుణారసము కలయు రతి కాంక్షలను కరుణారసము. అలరుమై పులకలను అద్భుత రసం. భరించగదయ్య అన్ని రసములు నీవు ఇవురుచునవ్వెనిదే తేనె మోవి రసము. यः अगुंशुं गृह्णाति एति नः प्राण इति प्राणः एतु परावत इति परावतः इति आह। आयुः एव प्राणमिति प्राणम् आत्मन् धत्ते अमृतम् असि प्राणायेति प्राणाय त्वा इति हिरण्यम् अभिवीति अनिति अमृतम् वै हिरण्यम्। आयुः प्राण इति प्राणः अमृतेन एव आयुः आत्मन् धत्ते शतमानमिति शतमानं भवति शतायुरिति शता आयुः पुरुषः शतेन्द्रिय इति शता इन्द्रियः आयुषि एव इन्द्रिये प्रतीति तिष्ठति। अपः उपेति स्पृशति भेषजं वै आपः भेषजम् एव कुरुते। वायुः असि प्राण इति प्राणः नाम सवितुः आधिपत्य इत्याधिपत्ये अपानमित्यपानं मे दाह। चक्षुः असि श्रोत्रं नाम धातुः आधिपत्य इत्याधिपत्ये आयुः मे दाह। रूपम् असि वर्णः नाम बृहस्पतेः आधिपत्य इत्याधिपत्ये प्रजामिति प्रजा मे दाह। ऋतम् असि सत्यं नाम इन्द्रस्य आधिपत्य इत्याधिपत्ये क्षत्रं मे दाह। भूतम् असि भव्यं नाम पितॄणाम् आधिपत्य इत्याधिपत्ये अपाम् ओषधीनां गर्भं धाः। ऋतस्य त्वा व्योमन इति विओमने ऋतस्य त्वा विभूमन इति विभूमने ऋतस्य त्वा विधर्मण इति विधर्मणे ऋतस्य त्वा सत्याय ऋतस्य त्वा ज्योतिषे प्रजापतिरिति प्रजापतिः विराजमिति विराजम् अपश्यत् तया भूतं च भव्यं च असृजत तां ऋषिभ्य इत्यृषिभ्यः तिरः अदधात्। तां जमदग्निः तपसा अपश्यत्। तया वै सह पृश्नीन् कामान् असृजत तत् पृश्नीना पृश्नित्वमिति पृश्नीत्वं यत् पृश्नयः गृह्यन्ते पृश्नीन् एव तैः कामान् यजमानः अवेति रुन्धे वायुः असि प्राण इति प्राणः। ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्पं वै पूर्णाहुतिः सर्पमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा।